CIET NCERT द्वारा प्रस्तुतम् अस्ति अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। अष्टम कक्षायाः संस्कृतपाठ्यपुस्तकं दीपकम्। पुस्तकस्य मङ्गलाचरणं सरस्वती प्रार्थना। जय जय हे भगवती सुरभारती तव चरणौ प्रणमामः। जय जय हे भगवती सुरभारती तव चरणौ प्रणमामः। नाद ब्रह्ममयी जय वागीश्वरी, नाद ब्रह्ममयी जय वागीश्वरी, शरणं ते गच्छामः। जय जय हे भगवती सुरभारती तव चरणौ प्रणमामः। त्वमसि शरण्या त्रिभुवनधन्या, त्वमसि शरण्या त्रिभुवनधन्या, सुरमुनिवन्दितचरणा। नवरसमधुरा कविता मुखरा, नवरसमधुरा कविता मुखरा, स्मृतिरुचिरुचिरा भरिणा। जय जय हे भगवती सुरभारती तव चरणौ प्रणमामः। आसीना भव मानसहंसे, आसीना भव मानसहंसे, कुन्दतुहिन शशिधवले। हरिजरतां कुरु बुद्धिविकासं, हरिजरतां कुरु बुद्धिविकासं, सितपङ्कजतनुविमले। जय जय हे भगवती सुरभारती तव चरणौ प्रणमामः। ललितकलामयी ज्ञानविभामयी, ललितकलामयी ज्ञानविभामयी, वीणापुस्तकधारिणी। मतिरास्तां नो तव पदकमले, मतिरास्तां नो तव पदकमले, अयि कुण्ठाविषहारिणी। जय जय हे भगवती सुरभारती तव चरणौ प्रणमामः। जय जय हे भगवती सुरभारती तव चरणौ प्रणमामः। प्रथमः पृष्ठः। प्रथमः पाठः। पृष्ठस्य दक्षिणभागे एकं QR कोड् अस्ति। अत्र QR कोड् मध्ये पाठसम्बद्धाम् अन्यसामग्री प्राप्नुमः। पाठस्य नाम अस्ति सङ्गच्छध्वं संवदध्वम्। अत्र कक्षायाः दृश्यमस्ति। शिक्षकस्य पुरतः छात्राः उपविशन्ति। ते परस्परं संवादं कुर्वन्ति। एका छात्रा वदति, नमस्ते आचार्य, अस्माकं विद्यालयस्य क्रीडोत्सवे पादकन्दुकक्रीडायां वयं विजयं प्राप्तवन्तः। शिक्षकः वदति, वर्धापनानि अभिनन्दनं भवताम्। अपि भवन्तः जानन्ति यत् भवतां प्रतिद्वन्द्विनः कथं पराजिताः? एकः छात्रः वदति, आम् जानामि आचार्य, अस्माकं दलस्य क्रीडकेषु परस्परं सम्यक् सामञ्जस्यम् आसीत्, किन्तु विपक्षीदले तत् न आसीत्। एका छात्रा अपि वदति, सत्यम् आचार्य, तस्य दलस्य क्रीडकेषु परस्परं मनोभेदः द्वेषभावः च आसीत्। ते अन्योन्यं सहयोगं न कृतवन्तः। शिक्षकः वदति, तर्हि वदन्तु विजयप्राप्त्यर्थं किं किम् आवश्यकम्? एका छात्रा वदति, मिलित्वा कार्यकरणम्, एकता, परस्परं सामञ्जस्यं च आवश्यकम्। शिक्षकः वदति, सत्यम् एव उक्तम्, एष एव सन्देशः वेदे सङ्गच्छध्वं संवदध्वम् इत्येवं प्रदत्तः। एकः छात्रः पृच्छति, आचार्य,
कस्मात् वेदात् गृहीतः एष सन्देशः? कः च अस्य अभिप्रायः? शिक्षकः उत्तरं ददाति। ऋग्वेदे संज्ञानसूक्तस्य एषः मन्त्रांशः। एतत् सङ्घटनसूक्तम् इत्यपि प्रख्यातम्। आगच्छन्तु वयम् अस्य सूक्तस्य प्रसिद्धान् 3 मन्त्रान् पठामः। द्वितीयः पृष्ठः। अस्मिन् पृष्ठे विद्यालयस्य प्रार्थना सभायाः चित्रमस्ति। तत्र एकः शिक्षकः, एका शिक्षिका, अन्ये च छात्राः उत्थाय पङ्क्तौ करबद्धेन अञ्जलिना सह प्रार्थनां कुर्वन्तः तिष्ठन्ति। अत्र एकः वृक्षः अस्ति। वृक्षे एकः मयूरः अस्ति। अस्मिन् पृष्ठे पाठस्य मुख्यभागः अस्ति। प्राचीनभारतीयज्ञानपरम्परायां वेदः साक्षात् ब्रह्म मुखनिसृता पवित्रतमा दैवी वाक् इति मन्यते। वेदस्य 4 संहिताः सन्ति। ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः चेति। इमे वेदाः अद्य विश्वस्य प्राचीनतमसाहित्यरूपेण विद्वद्भिः मन्यन्ते। भवन्तः सर्वे स्नात्वा शुद्धवस्त्राणि परिधाय पादत्राणं बहिः स्थापयित्वा अस्यां प्रार्थनासभायां समुपस्थिताः सन्ति। अतः आगच्छन्तु, प्रणामाञ्जलिं कृत्वा नेत्रे मीलयित्वा एकाग्रचित्तेन समवेतस्वरेण च वेदमन्त्राणाम् उच्चारणं कुर्मः। ॐ प्रथमः मन्त्रः। संगच्छध्वं संवदध्वं संवो मनांसि जानताम् देवाभागं यथा पूर्वे संजानाना उपासते। द्वितीयः मन्त्रः। समानो मन्त्रः समेतिः समानी समानं मनः सह चित्तमेषां समानं मन्त्रम् अभिमन्त्रयेवः समानेन वो हविषा जुहोमि। तृतीयः मन्त्रः। समानीव आकूतिः समाना हृदयानि वः समानमस्तु वो मनो यथा वः सुसहासति। तृतीयः पृष्ठः। मन्त्राणां भावार्थं जानीमः। प्रथमः मन्त्रः। संगच्छध्वं संवदध्वं संवो मनांसि जानताम् देवाभागं यथा पूर्वे संजानाना उपासते। पदच्छेदः। संगच्छध्वं संवदध्वं सं वः मनांसि जानताम् देवाः भागं यथा पूर्वे संजानानः उपासते। अन्वयः। कोष्टक मध्ये यूयम्। संगच्छध्वं संवदध्वं वः मनांसि संजानताम् यथा पूर्वे देवाः भागं संजानानः उपासते। भावार्थः। कोष्टकस्य आरम्भः। वेदस्य ऋषिः आङ्गिरसः परमेश्वरस्य सन्देशेन मनुष्यान् उपदिशति। कोष्टकस्य अन्तः। हे मानवाः, यूयं सर्वे कोष्टकमध्ये संगच्छध्वं स्वस्य परिवारे गणे समाजे राष्ट्रे विश्वे च मिलित्वा अग्रे गच्छत। सम्भूय अभ्युदयं साधयत। कोष्टकमध्ये संवदध्वं परस्परं सम्यक् विचारविनिमयं कुर्वन्तः एकस्वरेण वदत। कोष्टकमध्ये वः। युष्माकं कोष्टकमध्ये मनांसि परस्परं मनोभावान् कोष्टकमध्ये संजानतां सम्यक् जानीत। परस्परं मनोभेदः मास्तु। कोष्टकमध्ये यथा पूर्वे। यथा सृष्टेः प्रारम्भकाले कोष्टकमध्ये देवाः ब्राह्मणाः सृष्टाः अग्नि वायु आदित्यादयः ब्रह्माण्डीय शक्तयः कोष्टकमध्ये भागं सृष्टिनिर्माणयज्ञस्य साफल्यार्थं स्वं स्वं कर्तव्यं स्वीकृत्य कोष्टकमध्ये संजानानाः परस्परम् उत्कृष्टसमन्वयपूर्वकं
कोष्ठक मध्ये उपासते स्वं स्वं कर्म निर्वहन् तथैव यूयं मनुष्या अपि स्वस्य कुटुम्बस्य दलस्य लोकस्य च प्रगतये नित्यं सम्भूय स्वस्वकर्तव्यस्य सुचारुनिर्वाहं कुरुत। इत्थं यूयं सर्वे वैमनस्यं परित्यज्य ऐक्यभावेन जीवित तथा सर्वे अभीष्टफलानि च प्राप्नुत। द्वितीयः मन्त्रः। समानो मन्त्रः समितिः समानी समानं मनः सह चित्तमेषां समानं मन्त्रम् अभिमन्त्रयेवः समानेन वो हविषा जुहोमि। पदच्छेदः। समानः मन्त्रः समितिः समानी समानं मनः सह चित्तम् येषां समानं मन्त्रम् अभिमन्त्रये वः समानेन वः हविषा जुहोमि। अन्वयः। येषां मन्त्रः समानः समितिः समानी मनः समानं चित्तं सह कोष्ठक मध्ये अस्तु वह समानं मन्त्रम् अभिमन्त्रये वह समानेन हविषा जुहोमि। भावार्थः। कोष्ठक मध्ये येषाम् एकस्मिन् कर्मणि सह प्रवृत्तानां येषां कोष्ठक मध्ये मन्त्रः चिन्तनं कोष्ठक मध्ये समानः परस्परं सौहार्दपूर्णं भवतु। येषां च कोष्ठक मध्ये समितिः लक्ष्यसिद्धिः कोष्ठक मध्ये समानी समाना भवतु। कोष्ठक मध्ये मनः मनः च कोष्ठक मध्ये समानं स्वमनस्य पूर्णमस्तु। तथा च कोष्ठक मध्ये चित्तं बुद्धिजन्यं ज्ञानमपि कोष्ठक मध्ये सह एकीभूतमस्तु। गृहे वर्गे लोके च परस्परं द्वेषं विना सर्वे सुखेन सौहार्दपूर्णं जीवनं यापयेयुः। चतुर्थः पृष्ठः। हे मनुजाः कोष्ठक मध्ये वः युष्माकं कोष्ठक मध्ये समानं मन्त्रम् अन्योन्यमन्त्रणं सङ्घटितसङ्कल्पं च कोष्ठक मध्ये अभिमन्त्रये अहं संस्करोमि दिव्यभावेन योजयित्वा प्रकटयामि। तथा च कोष्ठक मध्ये वः सङ्घटितानां युष्माकं कोष्ठक मध्ये समानेन सामूहिक्या कोष्ठक मध्ये हविषा प्रार्थनया कोष्ठक मध्ये जुहोमि अहं ज्ञानयज्ञं सम्पादयामि। इत्थं ऋषयः महात्मनः च सर्वदा सम्मानस्य पूर्णं सङ्कल्पं मन्त्रणं च दिव्यभावेन योजयित्वा समाजे प्रचारयन्ति तस्य साफल्यार्थं च परमेश्वरं प्रार्थयन्ते। तृतीयः मन्त्रः। समानी व आकूतिः समाना हृदयानि वः समानमस्तु वो मनो यथा वः सुसहासति। पदच्छेदः। समानी वः आकूतिः समाना हृदयानि वः समानम् अस्तु वः मनः यथा वः सह असति। अन्वयः। कोष्ठक मध्ये हे मानवाः वह आकूतिः समानी कोष्ठक मध्ये अस्तु वह हृदयानि समाना कोष्ठक मध्ये सन्तु यथा वह सह असति कोष्ठक मध्ये तथा वह मनः समानमस्तु। भावार्थः। हे मानवाः कोष्ठक मध्ये वह युष्माकं कोष्ठक मध्ये आकूतिः संकल्पः कोष्ठक मध्ये समानी समानः अस्तु कोष्ठक मध्ये वह हृदयानि युष्माकं हृदयानि कोष्ठक मध्ये समाना सामरस्यपूर्णानि सन्तु। कोष्ठक मध्ये यथा येन कोष्ठक मध्ये वह युष्माकं कोष्ठक मध्ये सह संघटनं कोष्ठक मध्ये शोभनम् उत्कृष्टं च कोष्ठक मध्ये असति।
भवति तथा कोष्ठक मध्ये वह मनः युष्माकं मनः कोष्ठक मध्ये समानं सामञ्जस्ययुतम् एकरूपं च कोष्ठक मध्ये अस्तु अनेन एव परिवारे गणे समाजे राष्ट्रे विश्वे च सुखं शान्तिः मैत्रीभावः च विराजते। एतैः मन्त्रैः सङ्घटितरूपेण सहजीवनस्य कृते प्रेरणा लभ्यते। एतेन स्वजीवने लोके च प्रसन्नता सौमनस्यम् उत्साहः आयुः आरोग्यं विजयः समृद्धिः धर्मः ज्ञानप्राप्तिः आत्मतृप्तिः च भवति। अस्मिन् पृष्ठे सूर्यः उदेति खगाः उड्डयन्ते बालकाः बालिकाः च उत्थाय करबद्धेन अञ्जलिना सह प्रार्थनां कुर्वन्तः तिष्ठन्ति। पञ्चम पृष्ठः अस्मिन् पृष्ठे पञ्चस्तम्भाः सन्ति। प्रथमस्तम्भस्य शीर्षकम् अस्ति शब्दः, द्वितीयस्तम्भः अर्थः, तृतीयस्तम्भः हिंदी, चतुर्थस्तम्भः इंग्लिश। पंचमः स्तम्भः मातृभाषया अर्थं लिखत। प्रथमपङ्क्तौ संगच्छध्वम् अर्थः मिलित्वा गच्छत, हिंदी मिलकर चलो, इंग्लिश मे यू वॉक टुगेदर। पंचमः पङ्क्तौ रिक्तः अस्ति। अयं स्तम्भः छात्रैः स्वयं पूरणीयः। संवदध्वम् एकस्वरेण वदत, सहमतिपूर्वक बोलें, मे यू स्पीक इन वन वॉइस। रिक्त स्थान समवेत स्वरेण सम्मिलित स्वरेण सम्मिलित ध्वनि से बाय चैंटिंग इन यूनिसन। मनांसी चित्तानी मनो को माइंड्स। जानताम जानन्तु जाने मे यू नो। रिक्त स्थान देवाः ब्रह्मांडीय शक्तयः वैश्विक शक्तयः सृष्टि की मूलभूत शक्तियाँ कॉस्मिक फोर्सेस एंड सेलेस्टियल फिनोमेना। रिक्त स्थान संजानानाः एक मनसः भूत्वा एक विचार वाले होकर बीइंग एमिकेबल। रिक्त स्थान उपासते सेवन्ते श्रद्धापूर्वक कर्तव्य निर्वहन डिवोटेडली परफॉर्मिंग। रिक्त स्थान अभ्युदयम् अभिवृद्धि लौकिक उन्नति एलिवेशन एंड प्रोस्पेरिटी। रिक्त स्थान मंत्रः विचारः चिंतन कॉन्टेम्प्लेशन। रिक्त स्थान समितिः समाना प्राप्तिः समान सिद्धि कॉमन रेजोल्यूशंस। रिक्त स्थान वह युष्मभ्यम तुम्हारे फॉर यू। रिक्त स्थान अभिमंत्रये संस्कृत्य प्रचारयामि अभिमंत्रित करके प्रचारित करता हूँ। आई कॉन्सिक्रेट एंड प्रोपगेट। रिक्त स्थान हविषा प्रार्थनापूर्वकेन समर्पणेन प्रार्थनापूर्वक यज्ञाहुति द्वारा बाय ओब्लेटरी प्रेयर्स। रिक्त स्थान जुहोमि ज्ञान कर्ममयम यज्ञम साधयामि दिव्य यज्ञ कर्म को साधता हूँ या साधती हूँ। परफॉर्मिंग यज्ञ एंड डिवाइन ऑफरिंग्स। रिक्त स्थान आकुतिः संकल्पः संकल्प रेजोल्यूशन। रिक्त स्थान सुसह असति सुसंघटितः भवेत् सुसंघटित हो मे यू बी यूनाइटेड। रिक्त स्थान संहिता मूल मंत्र पाठः मूल वैदिक मंत्र पाठ ओरिजिनल वैदिक टेक्स्ट। रिक्त स्थान
ब्रह्मणा सृष्टिकर्ता परमेश्वरेण सृष्टि के निर्माता परमात्मा के द्वारा बाय द क्रिएटर ऑफ द यूनिवर्स रिक्त स्थान निर्वहन निर्वाहम अकुर्वन् निर्वाह किया टुक रिस्पॉन्सिबिलिटी रिक्त स्थान षष्ठ पृष्ठः अत्र इदम् अवधेयम् प्रथमः सामान्यतया गम धातुः परस्मैपदी अस्ति यदा सम इति उपसर्गयुक्तः गम धातुः भवति तदा तस्य आत्मनेपदरूपाणि भवन्ति यथा गम धन्ति गच्छति सम धन गच्छति संगच्छते द्वितीयः गम धातुः लोट् लकारस्य रूपाणि पश्यामः परस्मैपदम् अत्र चत्वारः स्तम्भः सन्ति प्रथमस्तम्भस्य शीर्षकः पुरुषः द्वितीयस्तम्भः एकवचनं तृतीयस्तम्भः द्विवचनं चतुर्थस्तम्भः बहुवचनं प्रथमपुरुषः गच्छतु गच्छतां गच्छन्तु मध्यमपुरुषः गच्छ गच्छतं गच्छत उत्तमपुरुषः गच्छानि गच्छाव गच्छाम आत्मनेपदम् अत्र चत्वारः स्तम्भः सन्ति प्रथमस्तम्भस्य शीर्षकः पुरुषः द्वितीयस्तम्भः एकवचनं तृतीयस्तम्भः द्विवचनं चतुर्थस्तम्भः बहुवचनं प्रथमः पुरुषः संगच्छतां संगच्छेतां संगच्छन्तां मध्यमपुरुषः संगच्छस्व संगच्छेथां संगच्छध्वम् उत्तमपुरुषः संगच्छै संगच्छावहै संगच्छामहै लोट् लकारः आज्ञा अर्थे भवति यथा छात्राः यूयम् उत्तिष्ठत यूयम् उपविशत आमन्त्रणार्थे भवति यथा भवन्तः आगच्छन्तु सार्धं क्रीडामः आशीर्वादार्थे भवति यथा आयुष्मान भव विजयी भव शिवास्ते पन्थानः सन्तु तृतीयः अस्मद् युष्मद् शब्दयोः द्वितीया चतुर्थी षष्ठी विभक्तिषु वैकल्पिकरूपाणि भवन्ति यथा अस्मद् द्वितीया विभक्तिः शाधि मां त्वां प्रपन्नं शाधि मा त्वां प्रपन्नं चतुर्थी विभक्ति देहि मह्यं वरदे वरं देहि मे वरदे वरं षष्ठी विभक्ति त्वमेव सर्वं मम देवदेव त्वमेव सर्वं मे देवदेव सप्तम पृष्ठः अत्र एकः कोष्ठः अस्ति कोष्ठे युष्मद् द्वितीया विभक्तिः अहं त्वां मोक्षयिष्यामि अहं त्वां मोक्षयिष्यामि चतुर्थी विभक्तिः नमः तुभ्यं कोष्ठक मध्ये नमस्तुभ्यं नमः ते कोष्ठक मध्ये नमस्ते षष्ठी विभक्तिः शिष्यः तव अहं शिष्यः ते अहम् अभ्यासात् जायते सिद्धिः प्रथमः संज्ञानसूक्तं सस्वरं पठत स्मरत लिखत च द्वितीयः अधोलिखितानां प्रश्नानाम् उत्तराणि पूर्णवाक्येन लिखत क सर्वेषां मनः कीदृशं भवेत् ख संगच्छध्वं संवदध्वम् इत्यस्य कः अभिप्रायः ग सर्वे किं परित्यज्य ऐक्यभावेन जीवेयुः घ अस्मिन् पाठे का प्रेरणा अस्ति तृतीयः प्रश्नः रेखांकित पदानि आधृत्य प्रश्ननिर्माणं कुरुत परमेश्वरः सर्वत्र व्याप्तः अस्ति अत्र परमेश्वर इति पदं रेखांकितम् ख वयम् ईश्वरं नमामः अत्र ईश्वरम् इति पदं रेखांकितम् ग वयम्
ऐक्यभावेन जीवामः। अत्र ऐक्यभावेन इति पदं रेखाङ्कितम्। घ ईश्वरस्य प्रार्थनया शान्तिः प्राप्यते। अत्र ईश्वरस्य इति पदं रेखाङ्कितम्। ग अहं समाजाय श्रमं करोमि। अत्र समाजाय इति पदं रेखाङ्कितम्। च अयं पाठः ऋग्वेदात् सङ्कलितः। अत्र ऋग्वेदात् इति पदं रेखाङ्कितम्। छ वेदस्य अपरं नाम श्रुतिः। अत्र वेदस्य इति पदं रेखाङ्कितम्। ज मन्त्राः वेदेषु भवन्ति। अत्र वेदेषु इति पदं रेखाङ्कितम्। अष्टम पृष्ठः। चतुर्थः प्रश्नः। पट्टिकातः शब्दान् चित्वा अधोलिखितेषु मन्त्रेषु रिक्तस्थानानि पूरयत। संवदध्वं समितिः आकुतिः भागं मनः हृदयानि जनाना समानं मनो हविषा सुसहासति मनांसि। क संगच्छध्वं रिक्तस्थान संवो रिक्तस्थान जायताम्। देवा रिक्तस्थान यथा पूर्वे सम रिक्तस्थान उपासते। ख समानो मन्त्रः रिक्तस्थानः समानी समानं रिक्तस्थान सह चित्तमेषाम्। रिक्तस्थान मन्त्रम् अभिमन्त्रये वः समानेन वो रिक्तस्थान जुहोमि। ग समानी व रिक्तस्थान समाना रिक्तस्थान वः समानमस्तु वो रिक्तस्थान यथा वः रिक्तस्थान। पंचमः प्रश्नः। पाठे प्रयुक्तान् शब्दान् भावानुसारं परस्परं योजयत। अत्र पूर्वभागे क संगच्छध्वं ख संवदध्वं ग मनः घ उपासते ङ वसूनि च विश्वानि छ आकुतिः। दक्षिणभागे सेवन्ते चित्तं मिलित्वा चलत संकल्पः समस्तानि एकस्वरेण वदत धनानि। षष्ठः प्रश्नः। उदाहरणानुसारेण लट्लकारस्य वाक्यानि लोट्लकारेण परिवर्तयत। यथा बालिकाः नृत्यन्ति बालिकाः नृत्यन्तु। क बालकाः हसन्ति रिक्तस्थान ख युवां तत्र गच्छतः रिक्तस्थान ग यूयं धावतः रिक्तस्थान घ आवां लिखावः रिक्तस्थान ङ वयं पठामः रिक्तस्थान। अस्मिन् पृष्ठे एकः बालकः एका बालिका च करबद्धेन अञ्जलिना सह प्रार्थनां कुरुतः। नवम पृष्ठः। योग्यताविस्तारः। प्रथमः वेदाः ऋग्वेदः यजुर्वेदः सामवेदः अथर्ववेदः। द्वितीयः ब्राह्मणानि ऐतरेयः शतपथः सामविधानं गोपथः गोपथः इत्यादयः। तृतीयः उपनिषदः कोष्ठकमध्ये प्रसिद्धाः। ईशः केन कठः प्रश्नः मुण्डकः माण्डुक्यः ऐतरेयः तैत्तिरीयः छान्दोग्यः बृहदारण्यकः इत्यादयः। चतुर्थः उपवेदाः आयुर्वेदः धनुर्वेदः गान्धर्ववेदः अथर्ववेदः स्थापत्यवेदः। पंचमः वेदोपाङ्गनानि षड्दर्शनानि। न्यायः वैशेषिकं सांख्यं योगः पूर्वमीमांसा उत्तरमीमांसा
कोष्ठक मध्ये वेदान्तः। षष्ठ वेदांगानि शिक्षा, व्याकरणं, छन्दः, निरुक्तं, ज्योतिषं, कल्पः। ऋग्वेदः। ऋग्वेदे मन्त्राणां संख्या 10,000 500 250 च मन्त्राः सन्ति। अस्य ग्रन्थस्य विभजनं द्विधा भवति। प्रथमः मण्डलक्रमः 10 मण्डलानि 85 अनुवाकाः 28,100 सूक्तानि। द्वितीयः अष्टकक्रमः 8 अष्टकाः प्रत्यष्टकम् 8 अध्यायाः आहत्य 64 अध्यायाः। अस्य पाठस्य आधारः ऋग्वेदस्य अन्तिमस्य 10ममण्डलस्य अन्तिमम् 190तमं सूक्तमस्ति, यत् संज्ञानसूक्तं, सङ्घटनसूक्तं वेति नामभ्यां प्रसिद्धमस्ति। परियोजनाकार्यं। प्रथमः अस्य सूक्तस्य भावार्थं मित्रैः सह मातृभाषया चर्चयत। द्वितीयः संज्ञानसूक्तम् इव ऋग्वेदस्य पञ्चानां सूक्तानां नामानि लिखत। तृतीयः संज्ञानसूक्तस्य आधारेण भवत्सु एकतां स्थापयितुं विविधान् उपायान् अध्यापकैः सह आलोचयत। इति प्रथमः पाठः समाप्तः। शृण्वन्तः आसन् अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। वाचनस्वरः सरस्वतीमिश्रा, ध्वन्याङ्कनम् अमरजीतसरकारः, निर्माणसहयोगः विनीतकुमार शर्मा, निर्देशनं तथा निर्माणं विमलेश चौधरी, एवं च प्रस्तुतिः CIET NCERT नवदेहली, भारतम्।